ॐ नमो भगवते वासुदेवाय। अथ एकपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच तं विलोक्य विनिष्क्रान्तमुज्जिहानमिवोडुपं दर्शनीयतमं श्यामं पीतकौशेयवाससं श्रीवत्सवक्षसम्भ्राजत् कौस्तुभामुक्तकन्धरं पृथुदीर्घचतुर्बाहुं नवकञ्जारुणेक्षणं नित्यप्रमुदितं श्रीमत्सुकपोलं शुचिस्मितं मुखारविन्दं बिभ्राणं स्फुरन्मकरकुण्डलं वासुदेवो ह्ययमिति पुमान् श्रीवत्सलाञ्छनः चतुर्भुजोरविन्दाक्षो वनमाल्यतिसुन्दरः लक्षणैर्नारदप्रोक्तैर्नान्यो भवितुमर्हति निरायुधश्चलन् पद्भ्यां योत्स्येनेन निरायुधः इति निश्चित्य यवनः प्राद्रवन्तं पराङ्मुखम् अन्वधावज्जिघृक्षुस्तं दुरापमपि योगिनां हस्तप्राप्तमिवात्मानं हरिणा सपदे पदे नीतो दर्शयता दूरं यवने सोद्रिकन्दरं पलायनं यदुकुले जातस्य तव नोचितम् इति क्षिपन्ननुगतो नैनं प्रापाहता शुभः एवं क्षिप्तोऽपि भगवान् प्राविशद्गिरिकन्दरं सोऽपि प्रविष्टस्तत्रान्यं शयानं ददृशे नरं नन्वसौ दूरमानीय शेते मामिह साधुवत् इति मत्वाच्युतं मूढस्तं पदा समताडयत् स उत्थाय चिरं सुप्तः शनैरुन्मील्य लोचने दिशो विलोकयन् पार्श्वे तमद्राक्षीदवस्थितं सतावत्तस्य रुष्टस्य दृष्टिपातेन भारत देहजेनाग्निना दग्धो भस्मसादभवत् क्षणात् राजोवाच को नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव च कस्माद्गुहां गतः शिष्ये किं तेजो यवनार्दनः श्रीशुक उवाच स इक्ष्वाकुकुले जातो मान्धातृतनयो महान् मुचुकुन्द इति ख्यातो ब्रह्मण्यः सत्यसङ्गरः स याचितः सुरगणैरिन्द्राद्यैरात्मरक्षणे असुरेभ्यः परित्रस्तैस्तद्रक्षां सोऽकरोच्चिरं लब्ध्वा गुहं ते स्वः मुचुकुन्दमथाब्रुवन् राजन् विरमतां कृच्छ्राद् भवान्नः परिपालनात् नरलोके परित्यज्य राज्यं निहतकण्टकम् अस्मान् पालयतो वीर कामास्ते सर्व उज्झिताः स्तुता महिष्यो भवतो ज्ञातयो मात्यमन्त्रिणः प्रजाश्च तुल्यकालीया नाधुना सन्ति कालिताः कालो बलीयान् बलिनां भगवानीश्वरो व्ययः प्रजाः कालयते क्रीडन् पशुपालो यथा पशून् वरं वृणीष्व भद्रं ते ऋते कैवल्यमद्यनः एक एवेश्वरस्तस्य भगवान् विष्णुरव्ययः
एवमुक्तः स वै देवा नभिवन्द्यमहायशाः असैष्टगुहाविष्टो निद्रया देवदत्तया स्वापं यातं यस्तु मध्ये बोधये त्वामचेतनः स त्वया दृष्टमात्रस्तु भस्मीभवतु तत्क्षणात् यवने भस्मसान्नीते भगवान् सात्वतर्षभः आत्मानं दर्शयामास मुचुकुन्दाय धीमते तमालोक्य घनश्यामं पीतकौशेयवाससं श्रीवत्सवक्षसं भ्राजत् कौस्तुभेन विराजितं चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलं प्रेक्षणीयं निर्लोकस्य सानुरागस्मिते क्षणम् अपि च वयसम्मत्त मृगेन्द्रोदारविक्रमं पर्यपृच्छन् महाबुद्धिस्तेजसा तस्य धर्षितः शङ्कितः शनकैराजा दुर्धर्षमिव तेजसा मुचुकुन्द उवाच को भवानिह सम्प्राप्तो विपिने गिरिगह्वरे पदभ्यां पद्मपलाशाभ्यां विचरस्युरुकण्टके किं स्वित्तेजस्विनां तेजो भगवान् वा विभावसुः सूर्यः सोमो महेन्द्रो वा लोकपालोपरोऽपि वा मन्ये त्वां देवदेवानां त्रयाणां पुरुषर्षभं यद्बाधसे गुहाध्वान्तं प्रदीपः प्रभया यथा शुश्रूषतामव्यलीकमस्माकं नरपुङ्गव स्वजन्मकर्मगोत्रं वा कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्र ऐक्ष्वाकाः क्षत्रबन्धवः मुचुकुन्द इति प्रोक्तो यौवनास्वात्मजः प्रभो चिरप्रजागरश्रान्तो निद्रयोपहतेन्द्रियः स येऽस्मिन् विजने कामं केनाप्युत्थापितोऽधुना सोऽपि भस्मीकृतो नून मात्मीयेनैव पाप्मना अनन्तरं भवान् श्रीमान् लक्षितो मित्रसातनः तेजसा ते विषह्येण भूरि द्रष्टुं न शक्नुमः हतौजसो महाभाग माननीयोऽसि देहिनाम् एवं सम्भाषितो राज्ञा भगवान् भूतभावनः प्रत्याह प्रहसन् वाण्या मेघनादगभीरया श्रीभगवानुवाच जन्मकर्माभिधानानि सन्ति मेऽङ्गसहस्रशः न शक्यन्तेऽनुसङ्ख्यातु मनन्तत्वान्मयापि क्वचिद् रजांसि विममे पार्थिवान्युरुजन्मभिः गुणकर्माभिधानानि न मे जन्मानि कर्हिचित् कालत्रयोपपन्नानि जन्मकर्माणि मे नृप अनुक्रमन्तो नैवान्तं गच्छन्ति परमर्षयः तथाप्यद्यतनान्यङ्ग शृणुष्व गदतो मम विज्ञापितो विरिञ्चेन पुराहं धर्मगुप्तये भूमेर्भारायमाणानामसुराणां क्षयाय च अवतीर्णो यदुकुले गृह आनकदुन्दुभेः
वदन्ति वासुदेवेति वसुदेवसुतं हि मां कालनेमिर्हतः कंसः प्रलम्बाद्याश्च सद्विषः अयं च यवनो दग्धो राजन्स्तेतिग्मचक्षुषा सोऽहं तवानुग्रहार्थं गुहामेतामुपागतः प्रार्थितः प्रचुरं पूर्वं त्वयाहं भक्तवत्सलः वरान् वृणीष्वराजर्षे सर्वान् कामान् ददामि ते मां प्रपन्नो जनः कश्चिन्न भूयोर्हति शोचितुं श्रीशुक उवाच इत्युक्तस्तं प्रणम्याह मुचुकुन्दो मुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरन् मुचुकुन्द उवाच विमोहितोऽयं जन ईश मायया त्वदीयया त्वां न भजत्यनर्थदृक् सुखाय दुःखप्रभवेषु सज्जते गृहेषु योषित्पुरुषश्च वञ्चितः लब्ध्वा जनो दुर्लभमत्र मानुषं कथञ्चिदभ्यङ्गमयत्नतो नघ पादारविन्दं न भजत्यसन्मतिर्गृहान्धकूपे पतितो यथा पशुः ममैषकालोजितनिष्फलो गतो राज्यश्रियोन्नद्धमदस्य भूपतेः मर्त्यात्मबुद्धेः सुतदारकोशभू श्वासज्जमानस्य दुरन्तचिन्तया कलेवरेऽस्मिन् घटकुड्यसन्निभे निरूढमानो नरदेव इत्यहं वृतो रथे भास्वपदात्यनीकपैर्गां पर्यटन्स्त्वा गणयन् सुदुर्मदः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो हिरिवाखुमन्तकः पुरा रथैर्हेमपरिष्कृतैश्चरन् मतङ्गजैर्वानरदेवसंगितः स एव कालेन दुरत्ययेन ते कलेवरो विट्कृमिभस्मसंगितः निर्जित्य दिक्चक्रमभूतविग्रहो वरासनस्थः समराजवन्दितः गृहेषु मैथुन्यसुखेषु योषितां क्रीडामृगः पुरुष ईशनीयते करोति कर्माणि तपस्सु निष्ठितो निवृत्तभोगस्तदपेक्षया ददत् पुनश्च भूयेयमहं स्वराडिति प्रवृद्धतरशो न सुखाय कल्पते भवापवर्गो भ्रमतो यदा भवेज् जनस्य तर्ह्यच्युतसत्समागमः सत्सङ्गमो यर्हि तदैव सद्गतौ परावरेशे त्वयि जायते मतिः मन्ये ममानुग्रह ईशते कृतो राज्यानुबन्धापगमो यदृच्छया यः प्रार्थ्यते साधुभिरेकचर्यया वनं बिभिक्षद्भिरखण्डभूमिपैः न कामयेन्यं तव पादसेवनादकिञ्चन प्रार्थ्यतमाद्वरं विभो आराध्यकस्त्वां ह्यपवरगदं हरे वृणीत आर्यो वरमात्मबन्धनं तस्माद्विसृज्याशिष ईश सर्वतो रजस्तमः सत्त्वगुणानुबन्धनाः निरञ्जनं निर्गुणमद्वयं परं त्वां ज्ञप्तिमात्रं पुरुषं व्रजाम्यहं चिरमिह वृजिनार्तस्तप्यमानोऽनुतापै
रवितृषषडमित्रो लब्धशान्तिः कथञ्चित् शरणदसमुपेतस्त्वत्पदाब्जं परात्मन् न भयमृतमशोकं पाहि मापन्नमीश। श्रीभगवानुवाच सार्वभौममहाराज मतिस्ते विमलोर्जिता वरैः प्रलोभितस्यापि न कामैर्विहता यतः प्रलोभितो वरैर्यत्वमप्रमादाय विद्धि तत् न धीर्मय्येकभक्तानामाशिर्भिर्भिद्यते क्वचित् युञ्जानानामभक्तानां प्राणायामादिभिर्मनः अक्षीणवासनं राजन् दृश्यते पुनरुत्थितम् विचरस्व महीं कामं मय्यावेशितमानसः अस्त्वेव नित्यदा तुभ्यं भक्तिर्मय्यनपायिनी क्षात्रधर्मस्थितो जन्तून् न्यवधीर्मृगयादिभिः समाहितस्तत्तपसा जैह्यघं मदुपाश्रितः जन्मन्यनन्तरे राजन् सर्वभूतसुहृत्तमः भूत्वा द्विजवरस्त्वं वै मामुपैष्यसि केवलम्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे मुचुकुन्दस्तुतिर्नाम एकपञ्चाशत्तमोऽध्यायः।